भगवान की जय। महेश्वर भगवान की जय। हरिः ओं श्री वेदपुरुषाय नमः। श्रीमद्योगीश्वरयाज्ञवल्क्याय नमः। आरम्भाराहिमाला परिव्रतवनमालास्ति मालादिमाला धारन्धाराधिगात्तं विलसितभसितोद्धूलितं धूसराभम् वारं वारं वरोरस्थलमखिलमहापापपापोऽधिपोतम् स्मारं स्मारं स्मरारिं भजत मम मतिर्व्याघ्रगेहे सितारम् स्मारं स्मारं स्मरारिं भजत मम मतिर्व्याघ्रगेहे सितारम्। शिष्टानुष्टा चतुष्टा सुररुधिरझरे त्वं दिलात्तुङ्गदंष्ट्रात् तुष्टानुष्टाट्टहासत्रुटविधिगणाहोदरोदारवीर्य तिष्ठन्ते त्यन्धुगाधाभुवभुजतनानायुधा भद्रकाली कष्टन्ते भृङ्गरिन्नः समयतु विशदं व्याघ्रदेशेषकन्या कष्टन्ते भृङ्गलिन्नः समयतु विशदं व्याघ्रदेशेषकन्या। पद्मज भव युवति प्रमुखामर युवति परिचारक युवति विरति सरति सतत विरचित परिचरण चरणाम्भोरुहे। हरिः ओं। गर्वे भवरति गर्वे कृतगुरुमेर्वे सगिरिमुखोर्वे धरकुलधर्वे करदयितोर्वे धरसिकरोर्वे भणिपति गुरुवे स्मरकृत रामानुजमुनि नामाङ्कित बहुभूमाश्रयसुरधामालय वरनन्दन वरसुन्दरतरानन्द मन्दिरानन्द गुरुवनानन्द केलियुतन भृततर बृहतरत लीला चोर राजकुमार निजपति स्वैरस हरिहार समयन भृतोचित भणिपति गुरु भक्तिवासव सम्पद गृहेता रामचम्पक निबद्धे। जय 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 जगदेश्वर कमलापति करुणारस वरुणालय वेले चरणाम्बुज शरणागत करुणारस वरुणालय मुरबाधन करबोधन सफले कृत शरणागत जनतागम वेले। हरिः ओं। वेदपुरुष भगवान की जय। स्वस्ति नो मिमीतामस्विना भगः स्वस्ति देव्यदितिरनर्वणाः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुमप्रवामहे सोमम् स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा अवन्त विभवः स्वस्तये स्वस्ति नो रुद्रः पात्वंहसः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवती स्वस्ति नरेन्द्रश्चाग्निश्च स्वस्ति नो अदिते गृहे स्वस्ति बन्धामनुचरेम सूर्या चन्द्रमसा विवा पुनर्दधताघ्नता जानता सङ्गमेमहि स्वस्त्ययनन्दाक्षवरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नविन्दसखं समत्सु बृहद्यसो नाम विमारुहेम अम्भोमुचभाङ्गिरसङ्गयं च स्वस्त्या ध्येयं मनसा च तार्क्ष्यम् प्रयतमाणः प्रपद्ये स्वस्ति सं बाधस्वभयन्नो अस्तु। वेदपुरुष भगवान की जय। महर्षि स्वामी जी महाराज की जय।